ஸ்ரீபாதுகாசகஸ்ரம் பிரகீர்ணபத்ததிः தொடர்கிறது. ஸ்ரீமான் வேங்கடநாதார்யः கவிதார்க்கிககேசரி வேதாந்தாச்சார்யவர்யோ மே சந்நிதத்தாம் சதா ஹ்ருதி. त्वरितमुपगतानां श्रीमतो रङ्गभर्तुः त्वदुपहितपदस्य स्वैरयाद्रोत्सवेषु मुखरयति दिगन्तान् मुह्यतां त्वत्प्रशस्तौ विहितकुसुमवृष्टिः व्यावघोषीसुराणां मनसि नियमयुक्ते वर्तमानामुनीनां प्रतिपदमुपयान्ति भावनीयक्रमत्वं श्रुतिरिव निजशब्दैः पादुके रङ्गभर्तुः पदमनितरगम्यं व्यङ्क्तुमर्हा त्वमेव अविकलनिजचन्द्र आलोकसन्दर्शनीया प्रतिकलमुपभोग्य पादुके रङ्गभर्तुः मुकुलयितुमशेषं मौक्तिकज्योत्स्नयानः प्रभवसि तिमिरौघं पौर्णमासी निषेव हंसश्रेणी परिचितगतिः हारिणी कल्मषाणां मौळौ शम्भो स्थितिमधिगता मुग्धचन्द्रानुबद्धा राज्ञा मेघा रघुकुलभुवां
राज्ञामेका रघुकुलभुवां राज्ञामेका रघुकुलभुवां सम्यगुद्धारिका त्वं सम्यगुत्तारिका त्वं सम्यगुत्तारिता त्वं काले तस्मिन् क्षितिमधिगता काले तस्मिन् क्षितिमधिगता काले तस्मिन् क्षितिमधिगता पादुके जाह्नवीव पादुके जाह्नवीव पादुके जाह्नवीव स्वच्छाकारां श्रुतिसुरभितां स्वच्छाकारां श्रुतिसुरभितां स्वच्छाकारां श्रुतिसुरभितां स्वादुभावोपपन्नां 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 मार्गे मार्गे महितविभवां मार्गे मार्गे महितविभवां मार्गे मार्गे महितविभवां पादुके तीर्थभेदैः पादुके तीर्थभेदैः पादुके तीर्थभेदैः शीतस्पर्शां श्रमविनयिनीं शीतस्पर्शां श्रमविनयिनीं शीतस्पर्शां श्रमविनयिनीं गाहते मन्दमन्दं गाहते मन्दमन्दं गाहते मन्दमन्दं क्रीडालोलः कमलनिलया क्रीडालोलः कमलनिलया क्रीडालोलः कमलनिलया दत्तहस्तो युवा त्वां दत्तहस्तो युवा त्वां दत्तहस्तो युवा त्वाम् अभ्यस्यन्त्यो क्रममनुपमम् अभ्यस्यन्त्योः क्रममनुपमम् अभ्यस्यन्त्योः क्रममनुपमम् रङ्गभर्तुर्विहारे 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 स्थाने स्थाने स्वरपरिणतिं स्थाने स्थाने स्वरपरिणतिं स्थाने स्थाने स्वरपरिणतिं लम्बितस्तस्तदर्हां लम्भितस्तस्तदर्हां लम्भितस्तत्तदर्हां पर्यायेण प्रहितपदयोः पर्यायेण प्रहितपदयोः पर्यायेण प्रहितपदयोः पादुके श्रुत्युधारः पादुके श्रुत्युदारः पादुके श्रुत्युदारः सिञ्जानादस्फुरति युवयोः शिञ्जानादस्फुरति युवयोः शिञ्जानादस्फुरति युवयोः शृङ्खलाबन्धरम्यः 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 आसन्नानां दिवसम् आसन्नानां दिवसम् आसन्नानां दिवसम् अपुनर्नक्तमापादयन्ती अपुनन्नक्तमापादयन्ती अपुनन्नक्तमापादयन्ती स्फीतालोकामणिभिरभितः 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 प्राणिनामस्तदोषा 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 प्रह्वैर्जुष्टा विबुधनिवहैः प्रह्वैर्जुष्टा विबुधनिवहैः प्रह्वैर्जुष्टा विबुधनिवहैः पादुके रङ्गभर्तुः पादुके रङ्गभर्तुः पादुके रङ्गभर्तुः पादाम्भोजे दिशति भवति पादाम्भोजे दिशति भवति
पादाम्भोजे दिशति भवति पूर्वसन्ध्येव कान्तिम् पूर्वसन्ध्येव कान्तिम् रम्यालेकाललितगमना रम्यालेकाललितगमना पद्मरागादरोष्ठी पद्मरागादरोष्टीं मध्ये क्षामामणिवलयिनी मध्ये क्षामामणिवलयिनी मौक्तिकव्यक्तहासा मौक्तिकव्यक्तहासा श्यामा नित्यं हरितमणिभिः श्यामा नित्यं हरितमणिभिः शार्ङ्गिणः पादरक्षे शार्ङ्गिणः पादरक्षे मन्ये धातुर्भवसि महिला मन्ये धातुर्भवसि महिला निर्मितौ मातृकात्वम् निर्मितौ मातृकात्वम् स्थित्वा पूर्वं क्वचन भवति स्थित्वा पूर्वं क्वचन भवति भद्रपीठस्य मध्ये रत्नोदञ्छत्किरणनिखरा रङ्गिणः पादरक्षे व्याकीर्णानां नृपतिविहरात् देवी वर्णाश्रमाणां नूनं सीमा विभजनसहं निर्ममे सूत्रपातम् मातर्मञ्जुस्वनपरिणत प्रार्थना वाक्यपूर्वम् निक्षिप्तायां त्वयि चरणयोः पादुके रङ्गभर्तुः त्वय्यायत्तं किमपि कुशलम् जानतीनां प्रजानां पर्याप्तं तन्न खलु न भवत् आत्मनिक्षेपकृत्यम् कवितार्किकसिंहाय कल्याणगुणचालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।